वीरः हनूमान् कुम्भकर्णस्य उत्थापनम्। रणरङ्गम् आगतः प्रहस्तः वानरवीरैः सम्मुखीकृतः। वानरवीराः राक्षसाः च परस्परं ताडयन्तः मारितवन्तः। प्रहस्तस्य चत्वारः मन्त्रिणः वीरावेशेन युद्धं कुर्वन्तः वानरान् कदलीसस्यानि इव मारयन्तः अग्रे गतवन्तः। एतद्दृष्ट्वा वानरप्रमुखाः प्रहस्तमन्त्रिणः सम्मुखीकृतवन्तः। द्विविधः नाम वानरवीरः बृहतीं शिलाम् उन्नीय क्षिप्त्वा नरान्तकस्य वधं कृतवान्। दुर्मुखः नाम वानरवीरः समुन्नतनामकं राक्षसं, जाम्बवान् च महानादनामकं राक्षसं, तारः कुम्भहनुनामकं राक्षसं च संहृतवन्तः। एवं प्रहस्तस्य चत्वारः अपि मन्त्रिणः मृताः अभवन्। मन्त्रिणां संहारं प्रत्यक्षं दृष्ट्वा प्रहस्तः क्रोधेन अग्निः इव ज्वलन् वानरसेनायाः संहारम् आरब्धवान्। तदा नीलः प्रहस्तं सम्मुखीकृतवान्। प्रहस्तः बाणवर्षणं करोति चेत् नीलः शिलावर्षणं करोति स्म। प्रहस्तस्य बाणाः नीलस्य शरीरे व्रणान् कुर्वन्ति स्म, तथापि नीलः युद्धं कुर्वन् एव अस्ति। सः प्रहस्तस्य रथस्य अश्वान् मारितवान्, प्रहस्तस्य धनुः भञ्जितवान् अपि। अनन्तरं प्रहस्तनीलयोः बाहुयुद्धम् आरब्धम्। एतस्मिन् युद्धे नीलः प्रहस्तस्य शिरः भञ्जितवान्, प्रहस्तः गतप्राणः जातः। एतद्दृष्ट्वा राक्षसाः रोदनं कुर्वन्तः लङ्कां प्रति गतवन्तः। एवं प्रत्यागताः यदा रावणं प्रहस्तवधं निवेदितवन्तः, तदा सः नितरां क्रुद्धः अभवत्। तेन निश्चितं यत् मया एव इदानीं युद्धार्थं गम्यते इति। अनन्तरं सः रथम् आरुह्य रणरङ्गं प्रति प्रस्थितवान्। यदा सः नगरात् बहिः आगतवान्, तदा शिलावृक्षादीन् गृहीत्वा युद्धार्थं सन्नद्धान् वानरान् दृष्टवान्। रणरङ्गाभिमुखम् आगच्छन्तं रावणं दूरात् दृष्ट्वा रामः विभीषणं पृष्टवान्। रावणेन सह विशाला सेना अस्ति एव। तन्मध्ये उन्नतध्वजयुक्तेषु रथेषु उपविश्य आगच्छन्तः बहवः दृश्यन्ते, ते के इति। तदा विभीषणः राक्षसवीराणां परिचयं निवेदितवान्। रावणेन सह तदीयः पुत्रः अकम्पनः, इन्द्रजित् च आस्ताम्। अतिकायः महोदरश्चापि आस्ताम्। पिशाचः, त्रिशूरः, कुम्भः, निकुम्भः इत्यादयः अन्ये वीराः अपि आसन्। रावणस्य तेजः दृष्ट्वा रामः आश्चर्यचकितः, यतः तादृशं तेजः सामान्येषु देवदानवेषु द्रष्टुं न शक्यः आसीत्। अभिमुखम् आगच्छन्तं रावणं दृष्ट्वा रामः सन्तुष्टः अभवत्। एतेन अविवेकिना दुष्टेन सीतापहरणं यत् कृतं, तदर्थं प्रतीकारसाधनार्थं एषः योग्यः समयः इति आलोचितवान् सः। रामेण सह लक्ष्मणः अपि युद्धार्थं सन्नद्धः अभवत्। वानरसेनायां भीतिं जनयतः अग्रे आगच्छतः रावणस्य अभिमुखं सुग्रीवः आगतः। रावणः सुग्रीवं तृणाय मन्यमानः एकेन एव बाणप्रहारेण मूर्छितं कृतवान्। एतत् दृष्ट्वा राक्षसाः सन्तोषेण ध्वनिं कृतवन्तः। एतद्दृष्ट्वा गवाक्षः, गवयः, वृषभः, ज्योतिर्मुखः, नभः इत्यादयः वानरवीराः स्वशरीरं वर्धयित्वा बृहतीः शिलाः उन्नीय रावणेन सह युद्धं कर्तुम् उद्युक्ताः अभवन्। रावणः तान् सर्वान् लीलया निवारितवान्। तदा रावणस्य पराक्रमातिशयात् भीताः वानराः रामसमीपं गतवन्तः। वायुना नीयमानानि शुष्कपर्णानि इव स्थितां वानरसेनां रक्षितुं रामः अग्रे आगतवान्। एतद्दृष्ट्वा लक्ष्मणः निवेदितवान्,
अग्रज, रावणस्य संहारार्थं मह्यम् अवकाशं ददातु इति। तदा रामः अस्तु तावत्, किन्तु युद्धे विशेषजागरूकता भवतु इति उक्त्वा आशिषा अनुगृह्य लक्ष्मणं प्रेषितवान्। लक्ष्मणः रावणस्य अभिमुखम् आगतः। एतद् दृष्ट्वा हनूमान् झटिति अग्रे आगत्य वामहस्तम् उन्नीय रावणस्य पुरतः स्थित्वा, आये रावण, भवान् देव दानव यक्ष राक्षसादीन् जितवान् स्यात् नाम, किन्तु वानराः एव भवतः हननं करिष्यन्ति। अहं स्वयं मम हस्तेन भवन्तं संहरिष्यामि इति उक्तवान्। एतत् श्रुत्वा रावणः उपहासपूर्वकम् उक्तवान्, अये वानर, आहो धैर्यं भवतः, केनचित् वानरेण रावणः मारितः इति कीर्तिः प्राप्तव्या वा भवता, किन्तु एतत् असाध्यं, यतः मम एकः बाणप्रहारः एव भवन्तं यमसदनं प्रेषयिष्यति इति। रावण, भवतः पुत्रः अक्षः मया संहृतः, इदानीं भवतः संहारः अपि क्रियते इति उक्तवान् हनूमान्। तदा रावणः स्वहस्तेन हनूमन्तं वक्षस्थले प्रहृतवान्। तदा क्रुद्धः हनूमान् अपि रावणम् उरसि मुष्ट्या प्रहृतवान्। तेन प्रहारेण रावणः तथा कम्पमानः जातः, यथा भूकम्पसमये पर्वतः कम्पमानः भवति। एतद् दृष्ट्वा वानराः हर्षनादं कृतवन्तः। रावणः हनूमतः पराक्रमस्य प्रशंसा कृतवान्। तदा हनूमान् क्रोधेन, धिक् मम पराक्रमं, मम मुष्टिप्रहारं प्राप्य अपि भवान् सजीवं तिष्ठति इति तु मम दौर्भाग्यम्। पुनः भवान् मां प्रहरतु, अहं प्रतिप्रहारेण भवन्तं यमसदनं प्रेषयिष्यामि इति उक्तवान्। क्रुद्धः रावणः मुष्ट्या बलात् हनूमन्तम् उरसि प्रहृतवान्। एतेन प्रहारेण हनुमान् विचलितः अभवत्। सः पुनः यावत् स्वस्थः जातः तावता रावणः नीलेन सह युद्धार्थं गतः आसीत्। नीलः वानरसेनायाः नायकः। रावणस्य बाणाः यदा तम् अपीडयन्, तदा सः रावणम् उद्दिश्य एकां बृहतीं शिलां क्षिप्तवान्। अत्रान्तरे स्वस्थः हनूमान् साक्षात् रावणस्य समीपम् आगतवान्। सः रावणम् उक्तवान्, अन्येन सह युद्धार्थं गत्वा आत्मानं रक्षितवान् भवान् इति। रावणः आत्मनः उपरि पतन्तीं महाशिलां बाणैः विच्छिद्य धूलिसात् कृतवान्। अनन्तरम् आग्नेयास्त्रेण नीलं मूर्छितं कृत्वा लक्ष्मणस्य अभिमुखं गतवान्। अये राक्षसराज, किं वानरवीरैः सह युद्धेन मया सह युद्धं करोतु तावत् इति रावणम् उक्तवान् लक्ष्मणः। हे लक्ष्मण, भवतः आयुः समाप्तम्, अतः भवान् मम पुरतः आगतः अस्ति। अहम् इदानीं भवन्तं यमपुरीं प्रेषयिष्यामि इति उक्तवान् रावणः। अये पापात्मन्, अलम् आत्मस्तुत्या अहं भवतः शौर्यं पराक्रमं च सम्यक् जानामि। युद्धार्थं सन्नद्धः अस्मि अहम् इति उक्तवान् लक्ष्मणः। तदा क्रुद्धः रावणः लक्ष्मणस्य उपरि बाणवर्षणं कृतवान्। लक्ष्मणः तु स्वबाणैः तान् बाणान् छिन्नवान्। एवं तयोः बाणयुद्धं दीर्घकालं प्रवृत्तम्। युद्धे लक्ष्मणः मूर्छां गतवान्। रावणः झटिति अग्रे आगत्य लक्ष्मणं हस्ताभ्याम् उन्नीय नेतुम् उद्युक्तः, किन्तु तावता तत्र आगतः हनूमान् मुष्ट्या रावणं कठोरं प्रहृतवान्। एतेन प्रहारेण रावणः उन्मुखः भूमौ पतितवान्। तस्य नेत्राभ्यां कर्णाभ्यां मुखात् च रक्तं निर्गतम्। एतद् दृष्ट्वा हनूमान् मूर्छावस्थां गतं लक्ष्मणम् उन्नीय रामसमीपं गतवान्। पुनः अल्पेव काले लक्ष्मणः सचेतनः जातः। रावणः अपि सचेतनः जातः। रावणः पुनरपि युद्धार्थं सन्नद्धः जातः।
तदा रामः रावणस्य अभिमुखम् आगतवान्। एतद् दृष्ट्वा हनुमान् रामम् उक्तवान्, भवान् मम उपरि उपविश्य युद्धं करोतु इति। रामः तथैव कृतवान्। हनुमतः स्कन्धे उपविष्टः सः रथारूढेन रावणेन सह युद्धार्थम् अग्रे गतवान्। रावणः रामस्य वाहनं हनुमन्तम् उद्दिश्य तीक्ष्णान् बाणान् प्रयुक्तवान्। एतेषां बाणानां प्रहारतः हनुमान् किञ्चिदपि विचलितः न जातः। किन्तु रावणस्य कृत्यं दृष्टवतः रामस्य कोपः तु नितरां प्रवृद्धः। सः रावणरथस्य चक्राणि, ध्वजम्, अश्वान्, छत्रं, सारथिं च एकैकशः पातितवान्। अन्ते तीक्ष्णेन बाणेन रावणम् उरसि प्रहृतवान् सः। तदा रावणस्य हस्तात् धनुः च्युतम् अभवत्। रावणः मूर्छावस्थां प्राप्तवान्। पुनः सचेतनस्य रावणस्य मुकुटम् अर्धचन्द्राकारस्य बाणस्य प्रयोगेन पातयित्वा रामः उक्तवान्, अये रावण, अनेकैः वीरैः सह युद्धं कृत्वा श्रान्तः स्यात् भवान्। अतः इतः गन्तुम् अनुज्ञा दीयते मया। विश्रान्तिसुखम् अनुभूय नवोत्साहं प्राप्य पुनः युद्धभूमिम् आगच्छतु। अनन्तरम् आवयोः युद्धं प्रचलतु इति। एतानि वचनानि श्रुत्वा आत्मनः दुरवस्थां स्मरन् रावणः नितरां लज्जितः अभवत्। अतुलपराक्रमशाली इति कीर्तिः अस्ति मम। देवेन्द्रादयः अपि मम नामश्रवणात् एव भीताः भवन्ति। एतादृशः अहम् अद्य रणरङ्गे शत्रोः कृपायाः प्राप्तं जातः अस्मि। अहो दौर्भाग्यं मम, धिक् माम्, धिक् मम पौरुषम् इति व्यथाम् अनुभवन् लज्जया सह लङ्कां प्रति गतवान्। रामलक्ष्मणौ युद्धे व्रणितानां वानराणां सेवार्थम् उद्युक्तौ जातौ। लङ्कां प्रति गतः रावणः यदा यदा रामबाणप्रहारं स्मरति तदा तदा लज्जां भीतिं च अनुभवति। भीतमनस्कः सः स्वानुचरान् उक्तवान्, इन्द्रम् अपि लीलया जितवन्तं मां कश्चन मानवः पराजितवान्। मया यत् महत् तपः आचरितं तत् व्यर्थं जातम्। ब्रह्मणा उक्तम् आसीत् यत् मानवात् भवतः अपायः भविष्यति इति। तत् सत्यम् एव जातम्। मानवात् अपि मम मरणं न भवेत् इति मया न प्रार्थितं यत् तत् इदानीं कष्टाय जातम्। हे राक्षसवीराः, इदानीं भवद्भिः सर्वैः महान् पराक्रमः प्रदर्शनीयः। शत्रवः संहरणीयाः च। नगरं जागरूकतया रक्षणीयम् अपि। केचन इदानीम् एव गत्वा कुम्भकर्णं निद्रातः जागरयन्तु इति। युद्धारम्भात् 9 दिनेभ्यः पूर्वं कुम्भकर्णः निद्रां गतः आसीत्। रावणस्य विश्वासः आसीत् यत् कुम्भकर्णः यदि उत्थाप्यते, यदि सः रणरङ्गं गच्छेत्, तर्हि रामलक्ष्मणयोः मरणं सम्भवेत् इति। यथा मम तथा कुम्भकर्णस्य शापपीडा कापि नास्ति इत्यतः सः निश्चयेन शत्रुं नाशयेत् इति रावणस्य विचारः आसीत्। रावणस्य आज्ञायाः अनुगुणं राक्षसाः चन्दनपुष्पमालादीनि भोजनपदार्थान् च स्वीकृत्य कुम्भकर्णस्य प्रासादं गतवन्तः। सः च प्रासादः सुविशालः आसीत्। राक्षसाः तं प्रासादं प्रवेष्टुम् एव कष्टम् अनुभूतवन्तः, यतः निःश्वासवायुः तान् दूरे पातयति स्म। भूतले स्थितः पर्वतः इव कुम्भकर्णः प्रासादे गम्भीरनिद्रायां मग्नः अस्ति। तस्य जागरणं न सुकरम्, तथापि अन्या गतिः नास्ति इत्यतः राक्षसाः तं जागरयितुम् उद्युक्ताः सन्ति। महता कष्टेन ते प्रासादस्य अन्तः गतवन्तः। कुम्भकर्णस्य पुरतः मांसस्य राशिं स्थापितवन्तः।
तस्य पार्श्वे सुरायाः भाण्डानि स्थापितवन्तः। कुम्भकर्णस्य शरीरं चन्दनेन लेपितवन्तः। पुष्पमालाभिः समग्रं शरीरम् अलङ्कृतवन्तः। उच्चस्वरेण कुम्भकर्णम् आहूतवन्तः। विविधं कोलाहलं कृतवन्तः। विविधवाद्यानि वादितवन्तः। कुम्भकर्णस्य शरीरम् आरुह्य इतस्ततः सञ्चारं कृतवन्तः। विविधैः आयुधैः शरीरे पीडां जनितवन्तः। एवं बहुविधाः प्रयत्नाः कृताः चेदपि किमपि प्रयोजनं न सिद्धम्। अनन्तरं राक्षसाः गदाभिः, मुसलैः, अन्यैः आयुधैः च कुम्भकर्णं सम्यक् प्रहृतवन्तः। तेनापि प्रयोजनं न सिद्धम्। अतः राक्षसाः अश्वान्, उष्ट्रान्, गर्दभान् च आनीय कुम्भकर्णस्य शरीरस्य उपरि इतस्ततः चालितवन्तः। एतादृशैः बहुविधप्रयत्नैः कुम्भकर्णः निद्रातः जागरितः। उत्थानसमनन्तरम् एव तीव्रा बुभुक्षा तम् अपीडयत्। पुरतः सिद्धं षड्रसोपेतम् आहारं दृष्ट्वा सः तस्य खादने उद्युक्तः अभवत्। मध्ये मध्ये तेन सुरा अपि पीता। यदा उदरं पूर्णं तदा सः राक्षसान् पश्यन् पृष्टवान्, मां किमर्थम् उत्थापितवन्तः भवन्तः? रावणः तु कुशली खलु? कापि विपत्तु न आपतिता खलु इति। कापि विपत् आगता अस्ति इति कुम्भकर्णः ज्ञातवान् एव। अतः सः प्रश्नार्थकदृष्ट्या राक्षसान् दृष्टवान्। रावणस्य मन्त्री यूपाक्षः कुम्भकर्णम् उद्दिश्य उक्तवान्, कुम्भकर्ण, इतः पूर्वं देवदानवदैत्यादिभ्यः अल्पा अपि आपत् न आगता आसीत्। इदानीं कश्चन मानवः वानरैः सह आगत्य लङ्कानगरीम् आक्रान्तवान् अस्ति। सीता आनीता इत्यतः क्रुद्धः रामः इदानीं लङ्कासमीपम् आगत्य भीतिं जनितवान् अस्ति। पूर्वं कश्चन वानरः आगत्य लङ्कायाम् अग्निं संयोज्य सेनासमेतम् अक्षकुमारं मारयित्वा प्रतिगतः आसीत्। इदानीम् आगतः रामः युद्धे रावणं पराजित्य करुणया रावणं प्रति प्रेषितवान्। शत्रोः दयायाः पात्रं सन् रावणः लज्जया लङ्कां प्रत्यागतवान्। कश्चन सामान्यः मानवः एतत् कृतवान् इत्यतः सर्वे राक्षसाः अवनतशिरस्काः सन्ति इति। युद्धे रावणः पराजितः इति वार्तां श्रुतवतः कुम्भकर्णस्य महान् क्रोधः आगतः। सः यूपाक्षं दृष्ट्वा उक्तवान्, अहम् इदानीम् इतः परं गत्वा वानरान् संहरिष्यामि। रामलक्ष्मणौ यमसदनं प्रेषयिष्यामि। अनन्तरम् एव रावणं द्रक्ष्यामि। वानराणां मांसं राक्षसेभ्यः खादनार्थं दत्त्वा रामलक्ष्मणयोः रक्तं स्वयं पीत्वा प्रत्यागमिष्यामि इति। क्रुद्धः कुम्भकर्णः विना चिन्तनं दर्पेण यत् उक्तवान् तत् श्रुत्वा महोदरः करौ योजयित्वा कुम्भकर्णं निवेदितवान्, महोदय, भवान् प्रथमं रावणं पश्यतु। सः यत् वदति तत् प्रथमं शृणोतु। अनन्तरम् उचितानुचितं विचार्य शत्रुसंहारार्थम् उद्युक्तः भवतु। राजाज्ञा शिरोधार्या अस्माकम् इति अनुवर्तते।